ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ ಪರಮ ಪೂಜ್ಯ ಗುರುಜಿಯವರ ದಿವ್ಯ ಪಾದಾರವಿಂದಗಳಿಗೆ ಪ್ರಣಾಮಗಳನ್ನು ಸಲ್ಲಿಸುತ್ತಾ ಇಂದು ನಾವು ನವಗ್ರಹ ಹೋಮದ ತರಬೇತಿ ಶಿಬಿರದಲ್ಲಿ ಬುಧಗ್ರಹ ಆರಾಧನೆಗೆ ಬೇಕಾದಂತಹ ಬುಧಗ್ರಹದ ಕಲಶಸ್ಥಾಪನ ಮತ್ತು ಆ ಬುಧಗ್ರಹದ ಪೂಜಾ ಮಂತ್ರಗಳನ್ನು ತಿಳಿದುಕೊಳ್ತಾ ಹೋಗೋಣ ಮೊದಲಿಗೆ ಉದ್ಬುದಷಿ बुधो देवता तृष्ट्छन्दः यं बीजं क्लीं शक्तिः ऊं कीलकम् यजमानस्य अधिदेवताप्रत्यधिदेवता सहित बुधग्रहप्रसादसिद्ध्यर्थम् बुधग्रहाराधने विनियोगः अथ करन्यासः ॐ उद्बुद्ध्यस्वाग्ने अङ्गुष्टाभ्यां नमः ॐ प्रतिजागृह्येण तर्जनीभ्यां नमः इष्टापूर्ते पूर्ते मध्यमाभ्यां नमः अयञ्च अनामिकाभ्यां नमः पुनः कृण्वग्रस्त्वापितरं युवानां कनिष्ठिकाभ्यां नमः अन्वातागुंसि त्वैतन्तुमेतं करतलकरपृष्ठाभ्यां नमः अनन्तर अङ्गन्या ॐ उद्भद्य हृदयाय नमः रतिजागृह्येण शिरसे स्वाह इष्टापूर्ते स हसृजेता शिखायैव षट् अयञ्च कवचायहुं पुनः कृण्वगुस्त्वापितरं युवानं नेत्रत्रयाय वषट् अन्वातागुंसे त्वयितं तुमेतम् अस्त्राय फट् भूर्भुवस्वरोमिति दिग्बन्धः ध्यानम् उदन्मुखो मागदजोऽस्तः आत्रेयगोत्राश्चरमण्ढलस्तः स चर्मो रुगधादिरोघ्नः ईशानभागे वरधः सुपीतः नीलाम्बरः नीलवपुः चतुर्भुजो दण्डजरश्च सौम्यः चर्मासिधृक् सोमसुतश्च सौम्यः सिंहादिरूढो वरदोऽस्तु मह्यम् प्रियङ्गोकलिका श्यामम् रूपेण प्रतिमं सौम्यं बुदं सोम्य प्रणमाम्यहम् पीतमाल्याम्बरधरंकारुतिं खड्गचर्मं कदापाणिं सिंहस्तवरदं शुभं गायत्रीमन्त्र बुध मन्त्र गायत्री रोहिणीशाय विद्महे पीतवर्णाय धीमहि तन्नो बुधः प्रचोदयात् अनन्तर बुधदेवता मन्त्र ॐ उद्बुद्ध्यस्वाग्ने प्रतिजागृह्येण मिष्टापूर्ते स घन्सृजेथामयिञ्च पुनः युवान मन्वातागं सित्वैतन्तुमेतम् बुधग्रह बुधग्रहः मन्त्र इदं विष्णुर्विचक्रमे त्रेदानि दधे पदम् स पागं सुरे प्रत्यदेवता मन्त्र विष्णारराटमसि रराटमसि विष्णोः पृष्टमसि विष्णोष्णप्रेयेस्त विष्णो श्रूरसि विष्णो ध्रुवमसि वैष्णवमसि विष्णवे बुधं पीतवर्णं पीतमाल्याम्बरधरम् पीतगन्धानुलेपनम् पीताश्व पीतश्चत्र ध्वजरतपथाका शोभितम् दिव्याश्वरतमारुह्या दिव्यं प्रदक्षिणे कुर्वाणम् ग्रहमण्डले प्रविष्टम् ईशान्यदिक्संस्थम् मगददेशाधिपतिम् आत्रेयसगोत्रजम् भरणीनक्षत्रजातं साङ्गं सायुधं सवाहनं सा सराष्ट्रम् सा सशक्ति सपत्ने सपुत्र सपरिवारसमेतम् अधिदेवता सहितम् सूर्यमण्डलस्य ईशान्यदिग्भागे भाणाकारमण्डले ॐ भोः बुधग्रहमावाहयामि ॐ भुवः बुधग्रहमावाहयामि ॐ सुवः बुधग्रहमावाहयामि ॐ भोर्भुवः सुवः बुधग्रहमावाहयामि स्थापयामि पूजयामि अथ षोडशोपचारपूजां करिष्ये बुधग्रह अष्टोत्तरशतनामावलिः ॐ बुधाय नमः ॐ बुधार्चिताय नमः ॐ सौम्याय नमः ॐ सौम्यचित्ताय नमः ॐ शुभप्रदाय नमः ॐ दृढव्रताय नमः ॐ दृढपालाय नमः ॐ श्रुतिजालप्रबोधकाय नमः ॐ सत्यवासाय नमः ॐ सत्यवचसे नमः ॐ श्रेयसाम्पतयेन्नमः ॐ अव्ययाय नमः ॐ सोमजाताय नमः ॐ सुखदाय नमः ॐ श्रीमते नमः ॐ सोमवंशप्रदीपकाय नमः ॐ वेदविदे नमः ॐ वेदात्मजाय नमः ॐ वेदान्तज्ञानभास्वराय नमः ॐ विद्या विचक्षणा येन नमः, ओम विद्वत्प्रेतेकरा येन नमः, ओम रुद्रवे नमः, ओम विश्वानुकुलासंचारा येन नमः, ओम विशेषा विद्यान विता येन नमः, ओम विदा गमासारक्ना नमः, ओम वीर्यवते नमः, ओम विगतज्वराय येन नमः, ओम त्रिवर्गपलाधा नमः ओम अनंताय नम ओंत्रिदशाधिपूजिताय नमः ओम बुद्धिमते नमः ओम बहुशास्त्रा नमः ओम बलिने नमः ओम बांध विमोचकाय नम वक्रतिवक्रगमनाय नम ओं वास्वाय नम ओं वसुधाधिपा नम नमः प्रसन्न वदनाय नमः ओम वन्ध्याय नमः ॐ अरेण्याय नमः ॐ वाग्वीलक्षणाय नमः ॐ सत्यवते नमः ॐ सत्यसङ्कल्पाय नमः ॐ सत्यभान्धवे नमः ॐ सदाधराय नमः ॐ सर्वारोगप्रशमनाय नमः ॐ सर्वमृत्युनिवारकाय नमः ॐ वाणिज्ञानिपुणाय नमः ॐ वश्याय नमः ॐ वाताङ्गाय नमः ॐ वातरोगहृते नमः ओम स्थूलाय नम ओं स्थर्युणाध्यक्षा नम ओम स्थूल सूक्षा ओम अप्रकाशाय नम ओम प्रकाशात्मनय नम ओम घनाय नम ओं गगनभूषणाय नम ओम विधिस्तु नम ओं विशालाक्षा नम ओं विदजन मनोहराय नम ओम, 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 ओम चारुशीलाय नम ओम सप्रकाशा नमः ओम चपलाय नमः ओम जितेन्द्रियाय नमः ओम उदामुखाय नमः ओम मखासक्ताय नमः ओम मगधाधिपतये नमः ओम हरये नमः ओम सौम्यवत्सर संजाताय नमः सोम प्रियकय नमः ओम सखिने नमः ओम सिंहादिूा नमः ओम सर्वज्ञाय नमः ओम शिखिवर्णा नमः ओं शिवंकारा नम ओं पीतंभराय नम ओं पीतवपुषे नम ओं पीतछत्रकिताय नम ओं नमः, नम ओं कार्यकर्य नम ओं नमः, नम ओत्रेय गोत्रा नम ओम अत्यंत विनयाय नम ओं विश्वपावनाय नम ओं चांपेयपुष्पा नम ॐ चरणाय नमः ॐ चारुभूषणाय नमः ॐ वीतरागाय नमः ॐ वीतभयाय नमः ॐ विशुद्धकनकप्रभाय नमः ॐ बन्धुप्रियाय नमः ॐ बन्धमुक्ताय नमः ॐ बाणम बाणमण्डलसंश्रिताय नमः ॐ अर्केशानप्रदेशस्थाय नमः ॐ तर्कशास्त्रविशारदाय नमः ॐ प्रशान्ताय नमः ॐ प्रीतिसंयुक्ताय नमः ॐ प्रियकृते नमः ॐ प्रियभाषणाय नमः ॐ मेधाविने नमः ॐ माधवसक्ताय नमः ॐ मिथुनाधिपतये नमः ॐ सुधिये नमः ॐ कन्याराशिप्रियाय नमः ॐ कामप्रदाय नमः ॐ घनपालश्रयाय नमः इति बुधग्रहाष्टोत्तरशतनामावणि सम्पूर्णम्